तन्नो विष्णु प्रचोदयात् स्वाहा। ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। हिरण्यवर्णां हिरणीं सुवर्णरहितस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातभेदो ममावह तां ममावह जातभेदो लक्ष्मीमनपगामिनीं चन्द्रां हिरण्यं विन्दे जङ्गामष्टं पुरुषानगं स्वाहा। अश्वपूर्वां प्रथमद्यां हस्तिनाथप्रबोधिनीं श्रियं देवीं बह्वये श्रीर्मा देवी दुषतां कांसोऽस्मितां हिरण्यप्राकारामार्द्रान्तरन्तीं वृत्तां तत्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिवो बह्वये श्रियं स्वाहा। चन्द्रां प्रभासां यशसां ज्वलन्तीं श्रियं लोके देवतिष्ठामुधारां तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे स्वाहा। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोरविल्वः तस्य बलानि तपसा न दन्तु मायान्तरायाश्च बाह्या लक्ष्मी स्वाहा।